स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीय मामृता। ॐ विश्वानि देवसवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। ॐ हिरण्यगर्भः समवर्ततागृहे भूतस्य यजातः पतिरेक आसीत् सदाद्भार पृथिवीं द्यामुते मां कस्मै देवाय हविषाविधेम। ॐ य आत्मदा बलदायस्य विश्व उपासते प्रशिषं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषाविधेम। ॐ यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषाविधेम। ॐ ये नद्यौडुक्रा पृथिवी च दृढा येन स्वः स्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषाविधेम। ॐ प्रजापते न त्वदेतान्यन्यो विश्वाजातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो वस्तु वयं स्याम पतयोरयीणाम्। ॐ स नो बन्धुर्जनिता सविधाता धामानि वेदभुवनानि विश्वा यत्र देवा अमृतमानशानास्तृतीये भामन्नध्यैरयन्त। ॐ अग्नेनय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मजुहुराण्णमेनो भूष्ठान्ते नम उक्तिं विधेम। ॐ अग्निमीडे पुरोहितं यजस्य देवमृत्विजं भूताडं रत्नधातमम्। ॐ स नः पिते वसूनवेग्ने सुपायनो भव स च स्वानः स्वस्तये। ॐ स्वस्ति नो मिमितामश्विना भगः स्वस्ति देव्यदितिरनर्वणः स्वस्ति पूषा असुरो दधातुनः स्वस्ति द्यावा पृथिवी सुचेतुना। ॐ शन इन्द्राग्ने भवतामवोभिः शन इन्द्रावरुणाडातहव्य शमिन्द्रा सोमा सुविताय शनियुः शन इन्द्रा पूषणा वाचसातौ। ॐ यच्चाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत्तेन त्यक्तेन भुञ्जिथा मा घृदः कस्य स्विधनम्। ॐ कुर्वन्नेवेह कर्माणि
जिजीविशेक्षतं समाह एवं त्वयि नान्यथेतोस्ति न कर्म लिप्यते नरे। ॐ असूर्या नामते लोका अन्धेन तमसा वृताः तांस्ते प्रेत्याभिगच्छन्ति ये के चात्महनो जनाः। ॐ स्तुता मया वरदा वेदमाता प्रचोदयन्तां पावमानी द्विजानाम् आयुः प्राणं प्रजापशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकम्। ॐ वेदाहमेतं पुरुषं महान्तम् आदित्यवरुणं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्युर्मामृतं गमय। ॐ शान्तिः शान्तिः शान्तिः।